ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु शैशिकप्रकरणे भवामः। तद्धितप्रकरणस्य अवान्तरप्रकरणं शैशिकप्रकरणं तस्मिन् भवामः। अस्य प्रकरणस्य अस्माकं क्रमे षष्ठः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं सर्वादौ तत्र उदीच्य ग्रामाच्च बह्वचोन्तोदात्तात् इति सूत्रस्थं विचारं समापितवन्तः। तत्र अस्य सूत्रस्य तत्र उदाहरणम् अस्माभिः शैवपूरम् इति साधितं। ततश्च तत्र अग्रिमं सूत्रं प्रस्थोत्तरपदपलद्यादिकोपधातन इति सूत्रं पठितं। तत्र प्रस्थोत्तरपदम् उदाहरणं दृष्टं माहिकी प्रस्थः इति। पलद्यादिगणे पठितात् शब्दात् शैशिके अर्थे उदाहरणं दृष्टं। पालदः अपि च कोपधस्य उदाहरणं दृष्टं नैलीनकः इति। एवञ्च त्रीणि इमानि उदाहरणानि अस्माभिः तत्र अण् प्रत्ययान्तानि दृष्टानि एतस्य सूत्रस्य उदाहरणत्वेन। ततः परं कण्वादिभ्यो गोत्रे इति सूत्रम् अस्माभिः पठितं। तत्र कण्वादिगणं पठितेभ्यः शब्देभ्यः तत्र गोत्रप्रत्ययान्तेभ्यः अण् प्रत्ययः भवति इति तस्य अर्थः ज्ञातः। तत्र कण्वः गर्गादिः काण्वस्य छात्राः काण्वाः इति उदाहरणम् अस्माभिः साधितं। ततः परम् इयश्च इति सूत्रम् अस्माभिः पठितं। तत्र गोत्रे यः इयं तदन्तात् अण् स्यात् इति तस्य अर्थः दृष्टः। तत्र दक्षस्य गोत्रापत्यं दाक्ष इति रूपं साधितं, तस्मात् अण् प्रत्ययः दाक्षाः इति रूपं साधितं। प्रत्युदाहरणं तत्र सौतङ्गमीयम् इति दृष्टं। सौतङ्गमेः इदम् अथवा सौतङ्गमेः छात्राः सौतङ्गमीयाः इति उदाहरणं दृष्टं। यद्यपि तत्र मूले तु सौतङ्गमेः इदं सौतङ्गमीयम् इत्येव उक्तं। ततः तत्रैव उक्तं गोत्रमिह इह शास्त्रीयं न तु लौकिकं। तत्र व्याख्यात्रापि उक्तं यद् भाष्यप्रामाण्येन इत्थम् अर्थः स्वीक्रियते। तेनेह न पाणिनीयं नाम पाणिनीयम् इत्यत्र तु तत्र अण् प्रत्ययः न भवति, परन्तु छप् प्रत्ययः एव भवति इति। ततः परम् अस्माभिः नद्वचः प्राच्यभरतेषु इति सूत्रं पठितं। तत्र इयश्च इत्यनेन सूत्रेण यः अण् प्राप्तः भवति तस्य निषेधः अत्र अथवा तस्य अयम् अपवादः निषेधमुखेन अत्र प्रतिष्ठते इति। तर्हि तत्र प्रौष्ठीयाः काशीयाः इति रूपद्वयम् अस्माभिः साधितं। ततः परं तत्र कश्चन सिद्धान्तः अपि अस्माभिः पठितः यत् भरतानां प्राच्यत्वेपि पृथुपादानम् अन्यत्र प्राच्यग्रहणे भरतानामग्रहणस्य लिङ्गम् इति। तेन तत्र व्याख्यात्रा उक्तं तेन नाम एतादृशसिद्धान्ताविष्करणेन औद्दालकिः पिता औद्दालकायनः पुत्रः इत्यत्र इयः प्राचाम् इति भरतेभ्यः लुङ् न भवति इति अस्माभिः तत्र पठितं। ततश्च अग्रे सूत्रं पठितं वृद्धिर्यस्याचामादिस्तद्वृद्धम् इति। तत्र यस्य समुदायस्य अचां मध्ये वृद्धिः नाम अचां मध्ये आदिः वृद्धिः तद्वृद्धसंज्ञं स्यात् इति तस्य अर्थः दृष्टः। ततश्च त्यदादीनि च इति सूत्रम् अस्माभिः पठितं। नाम त्यदादिगणपठिताः शब्दाः अथवा त्यदादिगणपठितानि शब्दस्वरूपाणि वृद्धसंज्ञानि भवन्ति इति तस्य अर्थः दृष्टः। एवञ्च एतावन्ति सूत्राणि अस्माभिः गतपाठे पठितानि। तत्र वृद्धसंज्ञा
कुतः परिचायिता एतत् सूत्रद्वयेन इति चेत् अग्रे इतः परं येन सूत्रेण प्रत्ययविधानं कर्तव्यं वर्तते तस्य सूत्रस्य कृते वृद्धसंज्ञकस्य वर्णस्य अपेक्षा भवति इत्यतः ग्रन्थकारेण आदौ तत्र वृद्धसंज्ञाविषये उक्तम्। ततश्च तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः अस्माभिः एवं दृष्टा। आदेः अचः वृद्धसंज्ञकत्वाभावात् आरम्भः इति। तत्र एवम् उक्त्वा वयम् इदानीम् अग्रिमस्य पाठस्य आरम्भम् अत्र करिष्यामः। तद्धितस्य शैशिकप्रकरणस्य अयं सप्तमः पाठः अग्रिमः पाठः अधुना तत्र भवति आरब्धः। तत्र वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति एवं वृद्धाच्छः इति। प्रकृतसूत्रे द्वे पदे स्तः। वृद्धात् पञ्चमी विभक्तेः एकवचनं भवति। द्वितीयं पदं छः इत्यत्र प्रथमाविभक्तेः एकवचनं भवति। प्रकृते शेषे इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतत् सर्वमपि लभ्यते। तत्र किं कथयति व्याख्याता इति पश्यामः। कथयति वृद्धसंज्ञकात् छः स्यात् जातादिष्वर्थेषु अर्थात् जातादयः अर्थाः के शैशिकाः अर्थाः इति। अतः वृद्धसंज्ञकात् छ प्रत्ययो भवति इति। अग्रे उच्यते अणोपवादः नाम अणः अयम् अपवादो भवति इत्यर्थः। नाम प्रकृते अण न प्रवर्तते, अणं प्रबाध्य अयं विशेषारम्भसामर्थ्यात् तस्य नाम छस्य प्रवृत्तिः वृद्धसंज्ञकात् भवति, नाम छ प्रत्ययः अत्र भवति इत्यर्थः। एवं किल तत्र उदाह्रियते मूले शालीयः इति। कथं विग्रहः शालायां जातः इत्यादिरर्थः, नाम अयम् अर्थो भवति अस्य। तर्हि तत्र शाला इति शब्दस्य वयं पश्यन्तः स्मः वृद्धसंज्ञा अस्ति एव। कुतः? तस्य यः आद्यः अस्ति अच् शकारोत्तरवर्ती आकारः सः तत्र वृद्धिसंज्ञकः वर्तते। अतः कृत्वा शाला इत्यस्य वृद्धसंज्ञा सम्पद्यते। अतः अस्मात् छ प्रत्ययः भवति, तस्य स्थाने ईयादेशः। शाला ईया ततः भत्वात् यस्य इत्यनेन लकारोत्तरवर्तिनः आकारस्य लोपः क्रियते। शाल ईय शालीय ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति शालीयः इति रूपं भवति तत्र सिद्धम्। एवमेव मालीयः इत्यपि तत्र उक्तं। तर्हि तत्रापि विग्रहः तत्र मालायां जातः इत्यस्मिन् अर्थे अथवा मालायां भवः अथवा यः कोऽपि शैशिकः युक्तियुक्तः अर्थः गृहीतुं शक्यः। तत्र माला इत्यस्मात् शब्दात् छ प्रत्ययः तस्य ईयादेशः माला ईय आलोपः माल ईय मालीय सुप्रत्ययः सस्य ऋत्वे विसर्गे सति मालीयः इति रूपं भवति तत्र सिद्धम्। अग्रे उच्यते एवं तदीयः इति। नाम तदीयः इत्यपि सिद्ध्यति, परन्तु तस्य वृद्धिर्यस्य चामादिस्तद्वृद्धम् इत्यनेन वृद्धसंज्ञा इति न, परन्तु त्यदादीनि च इत्यनेन सूत्रेण तस्य वृद्धसंज्ञा अवगन्तव्या इति। अस्तु, ततः तत्र तद् छ तद् ईय मेलनेन तदीय तदीया इति, अर्थात् छकारोत्तरवर्ती अकारस्तु तथैव तिष्ठति। तदीय सुप्रत्ययः तदीयः इति रूपं तत्र भवति सिद्धम्। समीचीनं। ततः तत्र एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। इदानीं छप्रत्यय तत्र
छप्रत्ययविधायकं सूत्रम् अस्माभिः वृद्धाच्छः इति पठितं, परन्तु इदानीं वृद्धसंज्ञाविधायकम् इतोपि तत्र वृद्धसंज्ञाप्रकरणे पठितं सूत्रम् अग्रे पठति। तच्च सूत्रम् इत्थं कथम् एङ् प्राचान् देशे इति। पुनः प्रथमाध्यायं प्रति प्रविष्टवान् ग्रन्थकारः। जानीमः प्रथमाध्यायस्य प्रथमे पादे एव अन्ते तत्र वृद्धसंज्ञाविधायकानि सूत्राणि अपि वर्तन्ते। ततः एव इदमपि सूत्रं भवति, 75तमं सूत्रं। तत्र एङ् इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति, प्राचाम् इति षष्ठ्यन्तं भवति, देशे इति सप्तम्यन्तं भवति। तत्र वृद्धिर्यस्य अचामादिस्तद्वृद्धम् इत्यस्मात् सूत्रात् वृद्धम् इति अनुवर्तते। यस्य अचाम् आदिः नाम तस्मात् सूत्रात् यस्याचामादिः इति अपि च वृद्धम् इत्यनयोः द्वयोः अनुवर्तनम् अत्र भवति। सम्यक्। तर्हि तत्र सूत्रार्थः उच्यते। व्याख्याता पश्यति, कथयति, देशविशेषनाम्नश्चेत् एङादिः एव वृद्धसंज्ञकः। एङादिः एव वृद्धसंज्ञकः इति नियमार्थं। पुनः पश्यन्तु, देशविशेषनाम्नश्चेत् नाम देशविदेशनाम्नः चेत् वृद्धसंज्ञा वक्तव्या इति तत्र मध्ये योजनीयं। व्याख्यातुः वाक्यम् अवगन्तुम् एतावान् भागः मध्ये योजनीयः। किं देशविशेषनाम्नः चेत् वृद्धसंज्ञा, एवं किल? तर्हि एङादिः एव वृद्धसंज्ञकः इति नियमार्थम् इति। तर्हि एङादिः नाम यस्य देशवाचकस्य शब्दस्य आरम्भस्थः वर्णः एङादिः वर्तते, तस्य एव एङादेः तत्र वृद्धसंज्ञा वक्तव्या इति। मूले पश्यन्तु, मूले उक्तं सूत्रार्थं पश्यन्तु। एङ् यस्य अचाम् आदिः, प्रकृते एङ् वर्णः च वृद्धौ नान्तर्भवति इति वयं जानीमः। एतद्वर्णद्वयमेव एङ् प्रत्याहारे अन्तर्भवति, एवं खलु? अतः किमुच्यते, एङ् यस्य अचाम् आदिः नाम यस्य अच समुदायस्य आदिः एङ् इति वर्तते, नाम एङ् प्रत्याहारस्थः यः वर्णः सः यदि आदिः वर्तते, तर्हि तत्र तादृशदेशवाचकस्य तदेव उच्यते एङ् यस्य अचामादिः तद्वृद्धसंज्ञकं स्यात् देशाभिधाने, नाम देशनाम्नि गम्यमाने इति। देशविशेषनाम तत्र तद् स्यात् यस्य आद्यः अच एङादिः भवति। तादृशस्य शब्दस्वरूपस्यापि वृद्धसंज्ञा भवति इति विशिष्टः कश्चन अत्र विषयः उक्तः इति सूत्रस्य अस्य अर्थो भवति। एवं किल? ततः अग्रे यानि उदाहरणानि तत्र मूले चर्चितानि वर्तन्ते, तेषाम् उदाहरणानां विषये न व्याख्याता किमपि कथयति। सः सूत्रार्थं केवलम् उक्त्वा अग्रिमं वार्तिकं प्रविष्टवान् अस्ति, परन्तु वयं तु मूले यानि उदाहरणानि उक्तानि वर्तन्ते तानि उदाहरणानि द्रक्ष्यामः। तत्रोक्तं मूले पश्यन् चेत् ज्ञायते। तत्र प्रथमम् उदाहरणम् एणि पचनीयः इति। तत्र कथं विग्रहः? एणि पचने जातादिः इति। नाम कश्चन देशः, तस्य देशविशेषस्य नामविशेषः एषः। कः? एणि पचनः इति। एणि पचने भवः अथवा एणि पचने जातः
इत्यादिविग्रहे सति एणिपचन इति शब्दात् तत्र एङ् प्राचान्देशे नैव एणिपचन इति शब्दस्य एव आदौ एङ् प्राचान्देशे इत्यनेन वृद्धसंज्ञा उच्यते, या च गतसूत्राभ्यां न प्राप्यमाणा आसीत्। केन वृद्धिर्यस्य चामादिस्तद्वृद्धम् इत्यनेन, अपि च त्यदादीनि च इति एताभ्यां द्वाभ्यां सूत्राभ्यामपि प्रकृते तत्र वृद्धसंज्ञा न प्राप्यमाणा आसीत्, या च वृद्धसंज्ञा अनेन सूत्रेण अत्र आरब्धा वर्तते। अस्तु, वृद्धसंज्ञा यदि प्राप्ता तर्हि वृद्धाच्छः इत्यनेन सूत्रेण च प्रत्ययः। एणि पचन ईय कस्मिन् अर्थे जातादिः अथवा भवादिः इति इत्यादौ शैषिके अर्थे इत्यर्थः। अतः एणिपचन छ ईयादेशः एणिपचन ईय एणिपचन ईय एणिपचनीय सुप्रत्ययः सस्य ऋत्विसर्गे सति एणिपचनीयः इति रूपं तत्र भवति सिद्धम्। समीचीनं। ततः गोनर्दीयः इति उदाहरणं प्रदत्तं। तत्रापि विग्रहः कथं, गोनर्दे भवः अथवा गोनर्दे जातादिः। गोनर्दोऽपि कस्यचन देशस्य नामविशेषः वर्तते। अत्रापि वयम् एणिपचन इति शब्दवत् पश्यन्तः स्मः। प्रकृतेपि आद्यः यः स्वरः वर्तते अथवा आद्यः यः अच् वर्तते प्रकृते बहुषु अच् वर्णेषु, सः अच् अर्थात् सः ओ इति वर्णः तत्र एङ् प्रत्याहारस्थः वर्तते। अपि च प्राचां तत्र देशविशेषस्यापि अभिधानत्वं तत्र जायमानं वर्तते। अतः प्रकृते देशात् छ प्रत्ययः तस्य स्थाने ईयादेशः गोनर्दीयः इति रूपं तत्र सिद्धं भवति। छ प्रत्ययः वृद्धसंज्ञाकारणात् उत्पन्नः, यस्य च वृद्धसंज्ञा एङ् प्राचान्देशे इत्यनेन उच्यते। एङ् प्राचान्देशे यदि नोच्येत तर्हि तु अस्य वृद्धसंज्ञायाः एव अभावः स्यात्, गतसूत्राभ्यां प्राप्तेः अभावात् इति। एवं खलु। ततः प्रकृते गोनर्दीयः इति रूपं सिद्ध्यति। गोनर्दः तत्र भाष्यकारस्य पतञ्जलेः एव स्थानविशेषः भवति। यत्र तस्य जन्मादिकम् अथवा यत्र तस्य कर्मत्वम् अथवा तस्य तत्र पैतृकी भूमिः वा अथवा तत्र स्वकीयः ग्रामः वा अथवा स्वकीयः देशविशेषः गोनर्दः आसीत्। अतः भाष्ये तत्र स्वयमेव कथयति भाष्यकारः, गोनर्दीयस्त्वेमाः, नाम गोनर्दीयः तु एवं कथयति इति इत्यादिः कथयति। अस्तु, ततः अग्रे उच्यते उदाहरणान्तरं किमपि प्रदत्तं तद्द्रष्टव्यं। भोजकटीयः इत्यपि दत्तं। तर्हि भोजकटे भवः अथवा भोजकटे जातः, भोजकटाख्ये देशे जातः इत्यर्थः। सः कः, भोजकटीयः। छ प्रत्ययः पूर्ववद्, ईयादेशः सर्वमपि पूर्ववदेव भवति इति। समीचीनम्। अग्रे कथयति मूले किं, पक्षे अणि ऐणिपचनः गौनर्दः भौजकटः इत्यादीनि रूपाणि अपि भवन्ति। एवं खलु। नाम प्राचान् देशे इदम् उच्यते वा न वा? एषा व्यवस्था, या व्यवस्था एतावता उक्ता अस्माभिः, सा तु प्राचां विषये वर्तते। ये प्राचः न सन्ति तेषां तु विषये एषा व्यवस्था न भवति। कुतः? प्राचां विशेषेण प्रकृते ग्रहणसामर्थ्यात्। तर्हि तेषाम् एषा व्यवस्था न भवति इति कृत्वा तत्र तु अन्यत्र तु तत्र अयं नाम एषा वृद्धसंज्ञा अपि तत्र न प्राप्नोति। केन? एङ् प्राचान् देशे इति वृद्धसंज्ञा न प्राप्नोति यदि, तर्हि तु एतेभ्यः एव शब्देभ्यः, केभ्यः? एणिपचन गोनर्द भोजकट इति एतत् शब्दत्रयात् अण भवति, अणेव भवति। तर्हि अणि सति क्रमशः रूपाणि ऐणिपचनः गौनर्दः भौजकटः इत्यादीनि अपि रूपाणि तत्र लब्धानि भवन्ति इति।
समीचीनम् इति तत्र एतावान् विशेषः एतत् सूत्रगतः वर्तते। इदानीम् अत्र पुनः अग्रे प्रत्युदाहरणम् उच्यते मूले। तद्द्रष्टव्यं किम् एङ् किम् आहिच्छत्रः कान्यकुब्जः इत्युच्यते। नाम एङ् इति नोच्यते तर्हि किं स्यात्? तर्हि तत्र उच्यते यः देशविशेषवाचकः शब्दः वर्तते सः नाम तस्मिन् अपेक्षिताः योग्यताः सर्वाः स्युः, परन्तु तस्य आद्यः वर्णः यदि एङ् प्रत्याहारस्थः नास्ति तथापि तस्य वृद्धसंज्ञा न भवति। यथा उदाहरणम् अहिच्छत्र इति। तर्हि अहिच्छत्र इत्यत्र तदेव शैशिके अर्थे इत्यस्मात् प्रकृते नाम अहिच्छत्र इति शब्दस्य आद्यः यः अच् वर्तते सः आद्यः अच् तन्नाम एङ् नास्ति, एङ् तत्त्वं न भजते, एङ् तत्त्वं न भजते इति कृत्वा तत्र अणेव भवति। अतः अहिच्छत्रे भवः आहिच्छत्रः इति रूपं सिद्धं भवति। एवमेव तत्र कान्यकुब्जः इत्यपि कश्चन देशविशेषः एवं खलु। तर्हि कान्यकुब्ज इत्यत्रापि तत्र छप्रत्ययः न भवति, अपि तु अणप्रत्ययः एव भवति। कान्यकुब्ज इत्यस्मात् शब्दात् अणि सति कान्यकुब्जः इत्येव रूपं लभ्यते। छप्रत्ययः यदि अभविष्यत् तर्हि तु तत्र तद् कान्यकुब्जीयम् इत्यादीनि अनिष्टानि रूपाणि लभ्यन्ते स्म। तानि न भवतु इति एतदर्थम् एव तत्र वार्तिककारेण अनयोः अत्र पार्थक्येन परिगणनं कृतं वर्तते। सम्यक्। वार्तिककारेण परिगणनं कृतमस्ति वा? नैव। एतत्तु गतसूत्रस्य प्रत्युदाहरणं वर्तते तावदेव। कस्य? एङ् प्राचान् देशे नाम एङादित्वं नास्ति। अहिच्छात्रः इत्यत्रापि अपि च कान्यकुब्जः इत्यत्रापि। अतः एव अनयोः देशवाचिनोः तत्र वृद्धसंज्ञा अपि न भवति। वृद्धसंज्ञा न भवति तर्हि वृद्धसंज्ञान् निमित्तीकृत्य उत्पद्यते यः प्रत्ययः छप्रत्ययः सः छप्रत्ययः अपि तत्र न भवति इत्यर्थः। समीचीनम्। एतावान् विषयः प्रकृते वर्तते अस्य सूत्रस्य उदाहरणेषु प्रत्युदाहरणेषु च। सम्यक्। तत्र अग्रे एकं वार्तिकं पुनः उच्यते। वा नामधेयस्य इति अस्ति अग्रे वार्तिकं। तत्र वा इति अव्ययपदं भवति। नामधेयस्य इति षष्ठीविभक्तेः एकवचनं भवति। वृद्धसंज्ञा इति एतद् प्रथमान्तं पदं भवति। वक्तव्या इति अपि प्रथमान्तमेव भवति। तत्र वार्तिकस्य अर्थः स्फुटः एव वर्तते। तत्र व्याख्याता कथयति किं रूढशब्दत्वम् इह नामत्वम् इति। नाम रूढः यः शब्दः व्यवहृतः वर्तते, सुपरिचितः वर्तते इति। तत्र न तु आधुनिकसङ्केतितत्वमेव इति। नाम आधुनिकसङ्केतितत्वम् एव प्रकृते न गृह्यते, परन्तु रूढशब्दत्वम् अत्र नामत्वेन गृह्यते। नाम यथा आधुनिकशब्दाः भवन्ति खलु, कथञ्चित् निर्मिताः भवन्ति, रूढ्यानलब्धाः भवन्ति। नाम प्राचीनकालादारभ्य ये प्रयुक्ताः न भवन्ति, तेषां शब्दानां प्रकृतिप्रत्ययाः पृथक् पृथक् रूपेण पृथक् पृथक् शब्देषु प्रयुज्यमानाः स्युर्नाम, परन्तु प्रकृते तेषाम् आधुनिकत्वं नाम ते शब्दाः
अधुना निर्मिताः वर्तन्ते धातुं स्वीकृत्य अथवा तत्र समासे पूर्वपदम् उत्तरपदं च स्वीकृत्य तयोः पृथक्तया निर्मितिः कृता वर्तते। अतः तादृशाः तत्र आधुनिकैः सङ्केतिताः ये शब्दाः भवन्ति अथवा आधुनिकाः ये शब्दाः भवन्ति ते शब्दाः तु अत्र न, परन्तु रूढशब्दत्वमेव अत्र ग्राह्यम् इति कथयति व्याख्याता। तेन घटीयम् इत्यादि सिद्धम् इति कथयति। नाम घटस्य इदम् इत्यस्मिन् अर्थे घटीयम् इत्यादयः अपि प्रयोगाः सिद्धाः भवन्ति इति। मूले तु तत्र किमुक्तं पश्यन्तु, दैवदत्तः दैवदत्तीयः, नाम देवदत्त इति शब्दः वर्तते, नामधेयत्वं तस्य वर्तते। नाम कस्यचन जनस्य नाम वर्तते देवदत्तः इति, तत्र देवदत्त इति नाम शब्दः वर्तते एवं किल। अतः प्रकृते तस्य वृद्धसंज्ञा भवति, परन्तु विकल्पेन भवति। अतः यस्मिन् पक्षे वृद्धसंज्ञा भवति तस्मिन् पक्षे देवदत्तस्य इदम् इत्यस्मिन् अर्थे देवदत्तीयम् इत्युच्यते। नाम तस्य इदम् इति चातुरर्थिकः खलु एव अर्थः, नैव सः शैशिकः एव खलु अर्थः, चातुरर्थिकस्तु पठितः, सः तु शैशिकः एव खलु अर्थः। अतः देवदत्तीयसुप्रत्यये सति देवदत्तीयः इति रूपं सिद्ध्यति। विकल्पेन एषा संज्ञा इति कृत्वा पक्षे देवदत्त इत्यस्मात् शब्दात् अणप्रत्ययोऽपि भवति। अतः देवदत्त अण आदिवृद्धौ सत्यां दैवदत्तः इति प्रयोगः तत्र सिद्धः भवति, देवदत्तस्य अयम् इत्यादि शैशिक अर्थेषु इत्यर्थः। एवं खलु। तर्हि एतावान् विषयः अस्मिन् सूत्रे वर्तते, एतत् सूत्रगतः वर्तते। किं सूत्रम्? एङ् प्राचान् देशे तत्र च पठितं यद्वार्तिकं वा नामधेयस्य वृद्धसंज्ञा वक्तव्या इति आभ्याम्। सम्यक्, एवं खलु। ततः अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयं वर्तते। अग्रिमं च सूत्रं प्रकृते भवति तत्र भवतष्ठच्छसौ इति। प्रकृतसूत्रे द्वे पदे स्तः भवतः इत्येकं पञ्चमी विभक्तेः एकवचनान्तं तद्भवति, ठक्छसौ इति द्वितीयं प्रथमाविभक्तेः द्विवचनान्तं तत्पदं भवति। तत्र ठक् च छश्च ठक्छसौ इति विग्रहः उच्यते। ततश्च प्रकृते वृद्धात् छः इत्यस्मात् सूत्रात् वृद्धात् इति अनुवर्तते। ततः शेषे तत्थिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि प्रकृते लब्धं भवति। तत्र भवतष्ठक्षसौ इत्यत्र मूले उक्तं किं पश्यन्तु, वृद्धात् भवतः एतौ स्तः इति। नाम वृद्धसंज्ञकात् यः भवति इति शब्दः वर्तते, एवं खलु। तस्मात् नाम तादृशभवतशब्दात् यस्य वृद्धसंज्ञा वर्तते, एतौ स्तः, एतौ नाम एतौ द्वौ प्रत्ययौ भवतः शैशिके अर्थे गम्यमाने। गौ ठक् इति एकः प्रत्ययः, शस् इति च अपरः प्रत्ययः भवति इत्यर्थः। सम्यक्। तत्र उदाह्रियते किं, भावत्कः इति। तत्र भवत् इत्यस्मात् शब्दात्, एवं खलु, तत्र भवतः अयम् अथवा भवतः इदम् इत्यादिषु अर्थेषु तदेव भवत् इत्यस्मात् शब्दात् ठक् प्रत्ययः आदौ क्रियते, ततः तत्र प्रयोगः साधनीयः अस्ति, भावत्कः, एवं खलु। तर्हि तत्र व्याख्याता कथयति,
इसु सुक्तान्तात् कः इस् उस् उक् तान्तात् इति खलु तत्र पठितम् अस्माभिः। भवति इति शब्दः तान्तः वर्तते, तकारः अन्ते यस्य सः तान्तः, अतः अस्मात् तान्तात् कप् प्रत्ययः भवति, अतः भवति क एवं किल, ठक् खलु अत्र, अतः कित्वात् आदिवृद्धिरपि भवति, अतः भावत्क सुप्रत्ययः सस्य ऋत्वे विसर्गे सति भावत्कः इति भवति, तत्र प्रयोगः सिद्धः सम्यक् एवं किल। छस् अपरः प्रत्ययः कः, छस् इति प्रत्ययः विहितः, तस्य किम् अवशिष्यते, छ। तत्र कथयति व्याख्याता मूले किं, जष्ट्वं भवदीयः भवतः अयम् इत्यादिषु विग्रहेषु भवत् इति शब्दात् छ प्रत्ययः, तस्य ईयादेशः भवत् ईय भवत् ईय, ततः तकारस्य स्थाने जष्ट्वेन दकारः भवद् ईय भवदीय इति प्रयोगः तत्र सिद्धः भवति, अतः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति भवदीयः इति लभ्यते एवं किल। ततः तत्र उच्यते, व्याख्याता कथयति, अग्रिमं विचारं प्रति प्रवेशयति अस्मान्, ननु भवच्छब्दात् छस्य ईयादेशे सति भत्वेन पदत्वस्य बाधात् कथं जष्ट्वं नाम अस्मिन् एव प्रयोगे भवदीय इति प्रयोगविषये एव कथयति, एवं खलु। भवत् शब्दात् छस्य ईयादेशः जातः भत्वेन पदत्वस्य बाधात्, नाम यचिभम् इत्यनेन स्वादिष्व सर्वनामस्थाने इति तस्य कृतायाः पदसंज्ञायाः बाधः खलु भवति, अतः प्रकृते भवति इति यः शब्दः तस्य पदत्वमेव नास्ति, तर्हि जष्ट्वं कथं, तकारस्य दकारः कुतः, अतः आह जष्ट्वम् इति मूले उक्तं, किमुक्तं, जष्ट्वं, तर्हि कथं जष्ट्वम् इति चेत् तदेव तद्विशेषकथनाय एव जष्ट्वम् इति विशेषेण तत्र उक्तवान्। तत्र कथयति व्याख्याता, सिति च इति पदत्वेन भत्वस्य बाधात् इति भावः, सिति च इति सूत्रं किल, तेन सूत्रेण तेन पदत्वेन भत्वस्य बाधात्, नाम सिति च इति इत्यनेन पदत्वं विधीयते, कदा, सिति परतः, छसि नाम छस् इति यः प्रत्ययः तस्मिन् सकारः इतसंज्ञकः, तादृशसितप्रत्ययः यदा परतः भवति, नाम छस् इति सित् वर्तते, सिति च ततः तेन ततः तस्मिन् परतः पूर्वं विद्यमानस्य पदसंज्ञा भवति, नाम भत्वस्य बाधो भवति। अयञ्च विषयः अस्माभिः पार्श्वम् इति रूपसाधनवेलायामपि तत्र स्फुटीकृत आसीत्, भवन्तः स्मरेयुः, समीचीनं। तत उच्यते, ननु भावतः इति कथम् अण् प्रत्ययः, एवं खलु, प्रयोगः भावतः इत्यपि श्रूयते, तत्र अण् प्रत्ययः कथं, कुतः कथयति, त्यदादीनि च इति भवच्छब्दस्य वृद्धतया छस्यैव युक्तत्वादित्यताः, नाम भोः भवच्छब्दः त्यदादिगणपठितः खलु, त्यदादिगणपठितत्वात् त्यदादीनि च इत्यनेन तस्य वृद्धसंज्ञा भवत्येव खलु, वृद्धसंज्ञा भवति यदि तर्हि तत्र छप्रत्ययेन भाव्यं खलु इति चेत् न तथा, तत्र उच्यते अग्रे मूले किम्, इत्यत आह किमाह वृद्धात् इत्यनुवृत्तेः शत्रन्तादणेव, प्रकृते वृद्धात् इत्यनुवर्तते, प्रकृते शत्रन्तः यः भवति शब्दः तस्य तु वृद्धसंज्ञा न, एवं खलु, कुतः, यतः त्यदादिगणे यः पठितः सः न शत्रन्तः, सः स्वतन्त्रः उदित् भवतु इति शब्दः तस्य भवत् इति यदवशिष्यते तत् परिगण्यते, तदितरस्य शत्रन्तादिकस्य ग्रहणं प्रकृते मा भूत् इति एतदर्थं तत्र
भवतु इत्यत्र विशेषेण तत्र भवतु इति शब्दस्य विशेषेण तत्र सर्वादिगणे पाठः क्रियते। अपि च तत्र उदितकरणमपि क्रियते। करणस्य तु अन्यानि अपि प्रयोजनानि सन्ति, परन्तु प्रकृते भवच्छब्दात् पृथक् कर्तुमपि उदितग्रहणं तत्र क्रियते। एवं खलु तत्र कथयति व्याख्याता त्यदादिषु भातेर्डवतुः इति पूर्वं पूर्वं अस्ति अस्माभिः। उणादिसूत्रं तद् उणादिसूत्रमिदम् अग्रे यद्यपि पठिष्यते, परन्तु प्रकृते पूर्वं बहुषु प्रकरणेषु अस्य अस्माभिः पठनं कृतं वर्तते। किं कथयति? भातेर्डवतुः इति डत्वन्तस्य एव पाठादिति भावः, डवत्वन्तस्य एव पाठादिति भावः। नाम भाधातोः डवतु प्रत्यये सति भवतु इति यः शब्दः सिद्धः भवति, उदित्, तस्य उकारः इति संज्ञकः भवति, भवति इत्येव अवशिष्यते। एवं खलु तस्य एव तत्र त्यदादिगणे पाठः उच्यते अथवा सर्वादिगणे पाठः मन्यते, न तु शत्रन्तस्य इति। तर्हि भवतु इत्यस्य भवति इति यः शब्दः अवशिष्यते तस्य एव वृद्धसंज्ञा त्यदादिगणे पाठात्। एवं किल, अन्यथा तु वृद्धसंज्ञा तस्य न भवति। अन्यः यः शब्दः शत्रन्तः यः तत्र न पठितः, त्यदादिगणे न पठितः, तस्य कथं वा वृद्धसंज्ञा भवितुम् अर्हति? अतः अवृद्धत्वात् तत्र अण एव भवति। अतः अणि सति भावतः इति रूपं तत्र सिद्धं भवति। सम्यक् इति एतावान् विषयः एतत् सूत्रगतः भवति। अग्रिमं सूत्रम् अत्र पठ्यते एवं, तच्च भवति इत्थं काश्यादिभ्यष्ठौ इति। तत्र विग्रहः सूत्रस्य एवं कर्तव्यः। काश्यादिभ्यः पञ्चमी विभक्तिः भवति, बहुवचनं च भवति। ठञ् ठौ ठञ् च ञठ च, प्रथमाविभक्तेः द्विवचनान्तमिदं भवति। काशी आदिः येषां ते काश्यादयः तेभ्यः काश्यादिभ्यः, एवं रीत्या विग्रहः अत्र ज्ञेयः। बहुव्रीहिसमासो भवति। ठञ्च ञिठ च, ठञ्ञिठौ इतरेतरयोगद्वन्द्वो भवति। प्रथमाविभक्तेः द्विवचनान्तम् इदं रूपं भवति। सम्यक्। ततः प्रकृतसूत्रं प्रति वृद्धार्थः इत्यस्मात् वृद्धात् इति अनुवर्तते। ततः शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, ये तत्सर्वमपि प्रकृते अनुवर्तते। सम्यक्। ततः किं कथयति व्याख्याता तत् पश्यन्तु। ठञ् ञिठ इति प्रत्ययौ स्तः। मूले तु किमुक्तम्? इकारः उच्चारणार्थः इति। तस्मिन् विषये अग्रे वदिष्यति। यद्यपि सूत्रार्थः अयमेव किं ठञ् ञिठ च, ञिठ इति प्रत्ययौ स्तः केभ्यः? काश्यादिभ्यः। तर्हि नूनमेव येषां शब्दानाम् आदिः शब्दः काशी इति वर्तते, तर्हि सः कश्चन गणविशेषः वर्तते। तत्र च केचन शब्दाः नूनमेव पठिताः स्युः। अतः अस्माभिः गणपाठः द्रष्टव्यः। गणपाठे काश्यादिगणे के शब्दाः पठिताः वर्तन्ते ते सकृत् पठनीयाः। तत्र कथयति काशी, चेदि, वेदि, सांयाति, संवाह, अच्युत, मोदमान, शकुलाः, हस्तिकर्षु, कुनामन्, हिरण्य, करण, गोवासन, भारंगी, अरिंदम, अरित्र, देवदत्त, दशग्राम, शौवावतान, युवराज, उपराज, देवराज, मोदन, सिंधुमित्र, दासमित्र, सुधामित्र, सोममित्र, छागमित्र, साधामित्र, सधमित्र। ततश्च आपदादिपूर्वपदात् कालान्तात् इति एकं गणसूत्रं तत्र भवति। आपद ऊर्ध्वं तत्। अयं तत्र
काश्यादिगणः वर्तते। सम्यक्। आम्, इदानीं व्याख्यातारम् अनुसरन्तु। किं कथयति? ठञ् ञिठः इति प्रत्ययौ स्तः इति तु विषयः स्पष्टः। अग्रे किमुच्यते? ञिठप्रत्यये ञि इति समुदायस्य आदिर्ञिटुडवः इति संज्ञायां प्रयोजनाभावात् ञकारः एव इत्, एवं खलु? तस्य ञित्स्वरः प्रयोजनम् इति। क्व? ञिठ इति प्रत्यये, एवं खलु? एवं किल? ञकारः एव इति संज्ञकः। इठ इति तु अस्य तु इतिसंज्ञा नास्ति। नाम समग्रस्य ञि इत्यस्य तु इतिसंज्ञा नास्ति। आदिर्ञिटुडवः इत्यनेन इतिसंज्ञा तत्र नोच्यते। कुतः? प्रयोजनं नास्ति। आम्, ञकारस्य केवलस्य इतिसंज्ञायां तु ञित्स्वरः प्रयोजनं वर्तते। इत्यादिर्नित्यं स च विशेषः स्वरप्रकरणे ज्ञातः भविष्यति। अग्रे उच्यते ठञः एव विधौ तु ङीप् स्यात्, टाब् न स्यात्। यदि ठञ एव विधिः यदि यत्र क्रियेत तर्हि तु ङीबेव स्यात्, टाब् न स्यात् यदि ठञ् इति उच्येत। क्व? स्त्रीलिङ्गे टिड्ढाणै द्वये सज्ज तयप ठक् ठञ् इति खलु उच्यते। अतः ठञन्तात् ङीप् स्यात्। अपेक्षितः कः? टाप् स्यात्। अतः ठञ् इति नोक्तम्। ठञ् एव केवलः नोक्तः, यतः सूत्रेण तु ठञः अपि विधानं क्रियते किल? ठञः अपि क्रियते, ञठः अपि क्रियते इति। तर्हि प्रकृतसूत्रेण वस्तुतः ठ इति, ठञः ठ इति अवशिष्यते, ञठः इठ इति अवशिष्यते। तत्र कथयति अग्रे किं? नन्वेवं सति इठप्रत्यये ठस्य इकादेशो न स्यात् इति। नाम इठप्रत्यये सति यः ठकारः वर्तते तस्य इकादेशः न स्यात् यदि इठप्रत्ययः इति उच्येत। केवलस्य ञकारस्य यदि उच्चारणस्थानं कुर्मः, अत्र इठ इति प्रत्ययः अस्ति इति च यदि वदामः, कुतः? अङ्गात् परत्वाभावात्। अङ्गात् परतः ठकारः न लभ्यते खलु? अङ्गात् परतः तु इकारः लप्स्यते। अङ्गात् परतः एव अव्यवहितः सः ठकारः अपेक्षितः भवति यदि तस्य स्थाने इकादेशः कर्तव्यः। इत्यत आह किमाह? इकारः उच्चारणार्थः मूले। नाम ञिठ इत्यस्मिन् प्रत्यये यः इकारः वर्तते सः इकारः उच्चारणसौकर्यार्थस्तत्र प्रयुक्तः वर्तते। वस्तुतः तस्य प्रयोजनं नास्ति इत्यर्थः। सम्यक् इति एतावता सूत्रं सम्यक्तया बोधयित्वा, तर्हि एतावता अस्माभिः किं ज्ञातं? प्रकृतसूत्रेण ठञ् इति प्रत्ययः क्रियते, अपि च ञिठ इति प्रत्ययः क्रियते। ठञः ठ अवशिष्यते, ञिठ इत्यस्यापि ठ एव अवशिष्यते, परन्तु ठञन्तात् ङिप् भवति, ञिठन्तात् तु ङिप् न भवति, ततश्टावेव भवति। अस्माकं कृते तु उभयविधमपि रूपम् अपेक्षितमेव भवति इति। समीचीनं भवतु। तर्हि तत्र उदाह्रियते आदौ किं? काशिकी इति तत्रुच्यते। काश्यां जातादिः इत्यर्थः ठञन्तात् ङीप्। तर्हि काश्यां जातः, काश्यां भवः इति काशी इत्यस्मात् ईकारान्तात् शब्दात् काशी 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 इकारान्तो वा ईकारान्तो वा, गणे तु ह्रस्व इकारान्तः श्रूयते। अस्तु, काशीति ह्रस्व इकारान्तः अपि गृहीतश्चेत् तस्मात् ठञ् सति पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धौ सति इकादेशे सति शकारोत्तरवर्तिनः इकारस्य लोपे सति काशिक इति। पुनः ठञन्तत्वम् अस्य वर्तते इति कृत्वा ठञन्तत्वात् तत्र ङीप् टिड्ढाणय इत्यनेन काशिक ई ककारोत्तरवर्तिनः अकारस्य लोपः काशिक् ई काशिकी इति रूपं तत्र भवति सिद्धं। सम्यक्।
ततः काशिका इति पक्षे तत्र कथयति व्याख्याता ञिठ प्रत्यये इकादेशे टाप् इति ञिठः ठ अवशिष्यते कथञ्चित् अतः काशीशब्दात् ञिठि सति ञिठ प्रत्यये सति ठकारः अवशिष्टः भवति तस्य इकादेशः काश् अपि च इक एवं खलु काशिका प्रकृते अदन्तत्वा टावेव यतः ङीपः प्रकृते निमित्तं ङीपे किमपि निमित्तं नास्ति अतः काशिका काशिक् आ काशिका आ काशिका भत्वात् अकारलोपे सति काशिका इति रूपं तत्र सिद्धं भवति एवं किल इति अस्ति अत्र कश्चन विशेषः भवतु अग्रे मूले अन्यदपि उदाहरणद्वयं प्रदत्तं वर्तते वैदिकी वैदिका अस्माभिः अस्मिन् गणे शब्दः खलु पठितः अग्रे चेदि इति एकः शब्दः पठितः ततः वेदि क्वचित् वेदि इत्यपि दृश्यते प्रायः व्याख्यातुः पुरतः विद्यमाने पाठे वैदि इति स्यात् तत्र वेदिर्देशविशेषः इति कथयति तत्र जातादिः इत्यस्मिन् अर्थे वेदि इति शब्दात् ठञ् प्रत्ययः ठञः पक्षे वैदिकी इति रूपं भवति आदिवृद्धिः इकादेशः आदिवृद्धिः इकारलोपः नाम वैदि इत्यत्र वेदि इत्यस्मिन् शब्दे यः इकारः तस्य लोपः वैद् इक वैदिक ततः ततः तत्र स्त्रीप्रत्ययः ङीप् टिड्ढाणय इत्यनेन वैदिकी इति रूपं सिद्धं भवति सुप्रत्ययः हल्ङ्यादनसोर्लोपे सति वैदिकी इति रूपम् अस्माकं सविधे लभ्यते ततः पक्षे टाप् प्रत्ययः भवति तत्र वैदिक न तदेव वेदि इति इत्यस्मात् शब्दात् ङिठ प्रत्यये सति ठकारः अवशिष्यते इकादेशः वैदिक इक नैव वैदि इक इकारलोपः वैद इक वैदिक ततः टाप् सति वैदिका इति रूपं तत्र भवति सिद्धम् इति अस्ति तत्र गणसूत्रम् अस्माभिः पठितं खलु गणपाठसमये तद् गणसूत्रम् अत्र विचारयति किं कथयति आपदादिपूर्वपदात् काला सूत्रमेवमस्ति आपदादिपूर्वपदात् कालान्तात् इति नाम तादृशं पदं यस्य पूर्वपदं यस्य पूर्वपदे तत्र आपद् इति भवति यस्य पूर्वपदम् आपद् इति भवति उत्तरपदं काल इति भवेत् तादृशशब्दात् अपि तत्र ठञ् प्रत्ययः इठ प्रत्ययश्च भवति सम्यक् तत्र कथयति व्याख्याता गणसूत्रं ठञ्यठावित्येव नाम अनेन सूत्रेणापि अनेन गणसूत्रेणापि ठञ्यठावेव भवतः परन्तु तत्र स्थितिः भिन्ना भवति स्थितिभेदकारणात् अत्र नाम शब्दानां स्थितिः अत्र का स्वीकर्तव्या तद् किञ्चित् वैभिन्यं भजते नाम पूर्वपदं सर्वदा आपत् इति स्यात् उत्तरपदं च तत्र कालशब्दः अपेक्षितः भवति काल इति इत्यनेन काल इति अपेक्षितं भवति उत्तरपदम् अतः विग्रहः कथम् तदेव आपत्काले भवा इति विग्रहः अथवा आपत्काले जाता इत्यादि वा विग्रहः तत्र कर्तव्यः अतः आपत्काल इति ततः अपि पूर्वं व्याख्याता कथयति आपदादिरिति तत्र अग्रे कथयति आपद् आदिः यस्य इति विग्रहः नाम गणसूत्रे विद्यमानस्य पदस्य आपदादिः आपदादिः पूर्वपदात्
आपदादिः पूर्वपदात् कालान्तादिति। तर्हि आपदादि कश्चन गणः अस्ति इति तत्र अस्माभिः अवधानं कर्तव्यं। यथा आपदादि पूर्वपदादित्युक्तं, तर्हि तत्र कथं विग्रहः कर्तव्यः? आदौ अस्य गणसूत्रस्यैव विग्रहः सम्यक्तया ज्ञातव्यः। आपदादिपूर्वपदात्, तर्हि आदौ यस्य सः आपदादिः कश्चन गणविशेषः, अथवा आपदादयः, ते आपदादयः अथवा सः आपदादिः पूर्वं वर्तते यस्मात् सः आपदादिपूर्वः, तादृश तद् आपदादिपूर्वपदं। पूर्वं चैतद् पदं च आपदादिपूर्वपदम्। आपदादिपूर्वपदं यस्य तत् आपदादिपूर्वपदं। कस्य? कालान्तस्य। उत्तरपदं तु प्रकृतकालं कालवाचकमेव खलु अपेक्षितं। परन्तु प्रकृते एकमेव उदाहरणं प्रदत्तं वर्तते, आपत्कालिकी आपत्कालिका इति। तर्हि ठञ् ङीप् ङिठे टाप्, ठञ् प्रत्ययः यत्र भवति आपत्काल इति शब्दात्, आपत्काले भव अथवा आपत्काले जाता इत्याद्यर्थेषु, नाम शैशिके अर्थे कस्मिंश्चित्, तत्र ठञ् प्रत्ययः यस्मिन् पक्षे भवति तत्र ठञन्तात् ङीप् भवति। आपत्काल ङीप्, आपत्काल इ, लकारोत्तरवर्धिनः अकारस्य लोपः, आपत्काल ठकारस्य इकादेशः खलु, आपत्काल इक आपत्कालिक, ततः ङीपि सति आपत्कालिकी इति रूपं सिद्धं भवति। ङिठे टाप् नाम ङिठे ङिठस्य किम् अवशिष्यते? ठ खलु अवशिष्यते, तस्य इकादेशः। अतः आपत्काल इक आपत्कालिका, ततः टापि सति आपत्कालिका इति रूपं। तदेव काशिकी काशिका इति यथा तद्वदेव आपत्कालिकी आपत्कालिका इति रूपद्वयं भवति तत्र सिद्धम्। समीचीनम् इति एतावान् विशेषः अत्र वर्तते। यद्यपि तत्र आपत्कालादि गणे के शब्दाः अथवा अन्यानि कानि तत्र उदाहरणानि सम्भवन्ति इति तु मूलेन दृश्यते, न च व्याख्यात्रा तत्र तादृशी चर्चा कृता। द्रष्टव्यम्, उदग्रन्थेषु कदाचित् प्रयोगान्तराणि अपि स्युः, अतः तत्र अवधानम् अस्माभिः नूनमेव स्यात् कर्तव्यं। सम्यक्। एतावत् प्रतिपाद्य ततः अग्रिमं सूत्रम् इदानीम् आरभते। अग्रिमं च सूत्रं भवति इत्थम्। वाहीकग्रामेभ्यश्च इति। क्वचित् वाहीकग्रामेभ्यश्च इत्यपि पाठः दृश्यते। भवतु। कथं विग्रहः? सूत्रे आदौ पदच्छेदः द्रष्टव्यः। वाहीकग्रामेभ्यः, पञ्चमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। च इति अव्ययपदं भवति। सम्यक्। तत्र वाहिकस्य वाहिके वा ग्रामाः, वाहिकस्य ग्रामाः अथवा वाहिके वा ग्रामाः, वाहिकग्रामाः, एवं खलु। वाहिकस्य ग्रामाः अथवा वाहिके वा ग्रामाः, ते वाहिकग्रामाः, तेभ्यः वाहिकग्रामेभ्यः इति, एवं खलु। प्रकृते तु व्याख्यात्र बाहिक इति बकारयुक्तः एव प्रयोगः स्वीकृतः वर्तते। अतः वयं व्याख्यातुः अनुसारं बकारयुक्तमेव पाठमत्र स्वीकुर्मः। अन्यत्र वकारयुक्तः पाठोऽपि वर्तते, तदनुसारमपि उदाहरणानि अत्र ज्ञातुं शक्यन्ते। भवयोरभेदः इति कश्चन प्रसिद्धः नियमः अस्ति एव। अग्रे यदि आयास्यति पठिष्यामः। भवतु। नाम बकारे वकारे च भेदो न भवति इति उच्यते। भवतु। नाम अग्रे उच्यते बाहिकाख्याः केचित् ग्रामाः, नाम केचन ग्रामाः वर्तन्ते, ते बाहिकाख्याः ग्रामाः वर्तन्ते। नाम अयं ग्रामः वर्तते, अयं बाहिकग्रामः वर्तते इति खलु उच्यते। तद्वत् नाम बाहिकः कश्चन देशविशेषः, तत्र विद्यमानाः ग्रामाः बाहिकाः ग्रामाः इत्युच्यते। एवं खलु। अग्रे किं कथयति? तद्विशेषवाचिभ्यः इत्यर्थः। नाम बाहिकग्रामविशेषवाचकाः सन्ति ये शब्दाः, तेभ्यः, एवं किल।
तर्हि तेभ्यः किम् इति चेत् ठञ्ठौ इत्यस्य पदस्य अनुवर्तनं भवति काश्यादिभ्यः ठञ्ठौ इति सूत्रात्। वृद्धात् इति अनुवर्तते शेषे तद्धिताः ज्ञाप्रातिपदिकात् इति सर्वमपि प्रकृते अनुवृत्त्या लभ्यते। एवं किल। तर्हि कः सूत्रार्थः तद् मूले उच्यते। पश्यन्तु, बाह्यिकग्रामवाचिभ्यः वृद्धेभ्यः नाम वाचिनः ते शब्दाः भवेयुः, वृद्धसंज्ञकाश्च भवेयुः। तर्हि तु वृद्धाच्च इत्यस्मात् वृद्धात् इत्यपि अनुवर्तते इत्यपि ज्ञेयम्। ठञ्ठौ स्तः इति कथयति। अग्रे कथयति तत्र मूले छस्यापवादः नाम छप्रत्ययस्य अयम् अपवादो भवति इत्यर्थः। सम्यक्। तर्हि तत्र उदाह्रियते किम्? कास्तीरन्नाम बाहिकग्रामः, कास्तीरिकी, कास्तीरिका, एवं रीत्या उदाहरणद्वयं तत्र भवति सिद्धम्। तत्र कास्तीरे जाता अथवा कास्तीरे भव इत्यादि शैषिक अर्थे कास्तीर इति शब्दात् तत्र ठञ् प्रत्ययपक्षे कास्तीरिकी इति रूपं साक्षात् तथैव यथा अस्माभिः रूपं काशिकी इति साधितं। ठञ् सति आदिवृद्धिः इकारलोपे सति सर्वं मेलयित्वा कास्तीरिकी इति रूपं भवति तत्र सिद्धम्। एवं खलु। अग्रे च कास्तीरिका इति उदाहरणं भवति ञिठ प्रत्यये पक्षे। तत्र ठ इत्येव विशिष्यते। इकादेशे सति टापि सति कास्तीरिका इति रूपं सिद्धं भवति। एवं किल। ततश्च तत्र ग्रामेभ्यश्च इत्यस्य सूत्रस्य वृत्तौ तावत् शाकलिकी, शाकलिका, मान्थविकी, मान्थविका इति उदाहरणद्वयं प्रदत्तं वर्तते। तान्यपि उदाहरणानि अत्र द्रष्टुं शक्नुमः। अथवा अन्ये ये केऽपि बाह्यिकग्रामवाचकाः शब्दाः वर्तन्ते तेभ्यः प्रकृते एतत् प्रत्ययद्वयम् अस्माभिः वक्तुं शक्यं। सम्यक्। भवतु नाम एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति एवम्। विभाषोऽशीनरेषु इति सूत्रस्य पदच्छेदं कुर्मः यदि विभाषा इति प्रथमान्तं पदं भवति, उशीनरेषु इति सप्तमी विभक्तेः बहुवचनान्तं भवति। सम्यक्। प्रकृतसूत्रं प्रति बाह्यिकग्रामेभ्यश्च इत्यस्मात् बाह्यिकग्रामेभ्यः इत्यनुवर्तते। ठञ्ठौ इति अनुवर्तते काश्यादिभ्यष्ठञ्ठौ इत्यस्मात्। वृद्धाच्छः इत्यस्मात् सूत्रात् वृद्धात् इति अनुवर्तते। शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समार्थानां प्रथमाद्वा इति सर्वमपि लभ्यते। एवं किल। तर्हि तत्र मूले सूत्रार्थः उक्तः, सः द्रष्टव्यः। पश्यन्तु, येषु ये ग्रामाः उशीनरेषु, उशीनरदेशे विद्यमानाः ये ग्रामाः वर्तन्ते तद्वाचिभ्यः नाम तद्वाचकेभ्यः शब्देभ्यः वृद्धेभ्यः वृद्धसंज्ञकाः ते भवेयुः। ठञ्ठौ वा स्तः नाम ठञ्ठौ प्रत्ययौ विकल्पेन भवतः। सम्यक्। एवं किल। नाम पक्षे छप्रत्ययोऽपि भविष्यति इति अर्थः। तत्र कथयति व्याख्यातः किम्? आं भवतु। अद्य तावत् अस्य वयं सूत्रार्थमेव पश्यामः। उदाहरणानि वयं तत्र अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव अस्माभिः तत्र उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च तद्धितेषु शैशिकप्रकरणस्यास्य अयं 7मः पाठः तत्र सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।